तो अनड्वान् बलिवर्दः, ये विभूषिताः क्षुतपरीतः बलिवर्दः तत्र कर्षणादो न नियुज्यते, तो वरागः मरिष्यते। ब्रह्मचारी च ब्रह्मचारिणः अपि भूषिताः न अध्येष्यन्ते। अनड्वान् ब्रह्मचारी च आहिताग्निश्च ते त्रय भुञ्जाना एव सिद्ध्यन्ति। आहिताग्नयः अपि भुञ्जाना सिद्ध्यन्ति। तत्र अग्नीनां परिचारकस्य परिचारके अपि आहिताग्निः इति पदं रूढी भवति। पर्यचारीत् अस्मा अनुपदिश्य प्रवासे अग्नय एव त्वां शुपीयते जातं ब्रह्म तस्मात् तम आचार्य जाया उवाच। तत्र आचार्य पत्नी तम उक्तवती ब्रह्मचारिन् आशान किन्नु नाशनासीति। हे ब्रह्मचारी, त्वया भोजनं न कृतं, किमर्थं त्वं भोजनं नाशनाति, किमर्थं नाशनासि? तत्र खलविदं प्रतिवचनं व्याधिभिः परिपूर्णोऽस्मि नाशिष्यामीति। तो सर्वत्र ब्रह्मणः सर्वात्मैक्यं वचनम् अस्य प्रतिवचनम् अहं व्याधिभिः परिपूर्णोऽस्मि नाशिष्यामि मम आधि। तत्र आधयः अपि व्याधिपर्यायत्वेन क्वचित् भवन्ति। यद्यपि आधि मनस्सन्तापः दूयमानेन मनसा अपि भोजनादौ तस्य प्रवृत्तिर्नाभूत्। तो खल्विदं प्रतिवचनम् ततः अतः प्रक्रमानुसारेण अत्र व्याधिशब्दस्य उपदेशलाभ प्रयुक्त चिंता कृत व्याधि विशेष परत्वम एव युक्तम। ये किं भवति इदानीं साम्प्रतिके किं भवति, ये आसन्न परीक्षायां यद् ज्वरः समायाति तस्य किं नाम भवति? क्यों जी? शिवम मणि त्रिपाठी जी, ज्वरः आसन्न परीक्षायाः कश्चित् फीवर इति नामधेयः भवति। तो यथा साम्प्रतिकानाम् अद्यत्वे तादृशं भवति तदानीमपि भवति स्म। तो तेन व्याधिभिः उच्यते उपकोसलो ह वै कामलायनः सत्यकामी जाबाले ब्रह्मवर्च्यम् उवास इत्युत्क्रमे तावदुपकोसलस्य ब्रह्मचर्यवासः श्रूयते। उपकोसलः कामलायनः उपकोसः कामलायनः सत्यकामे जाबाले ब्रह्मचर्यम् उवास। ये अस्य उपाख्यानस्य आरम्भः वर्तते। इत्यादि आरभ्य उपकोसलस्य ब्रह्मचर्यवासः श्रूयते। स तु 100 हवै वर्षाणि भगवान् प्रजापतौ ब्रह्मचर्यम् उवास इति। अत्रैव ब्रह्मोपदेशलाभार्थ व्रतग्रहणपूर्वक गुरुकुलवास रूपः। तो ब्रह्मोपदेशार्थम् इन्द्रस्य किं वर्तते, ये रामसराय जी सन्ति न वा? जी भवानी संपद प्रणंति संपद ये इंद्रः बृहस्पतिरिन्द्राय वर्षसहस्रं दिव्यवर्षसहस्रं हाँ जी जी भवति। जी। हाँ, शब्द पारायणम प्रोवा नाम तम जगह हम किंतु पुनर्दंत अद्य से मनुष्या यदि अधिकं जीवन्ति शतवर्षाणि जीवन्। एवमेव ब्रह्मविद्यासम्प्रदायेपि एवमेव भवति। वर्ष से अधिकम जीवित वर्ष सम जीवित चतुर्विश प्रकार विद्या अर्जितारी ना स्वाय उपकोसलो ह वै कामलायनः सत्यकामे जाबाले ब्रह्मचर्यम् उवास। ब्रह्मचर्यम् उवास इति उपक्रमे तावद् उपकोसलस्य ब्रह्मचर्यवासः श्रूयते। स तु एकं ये जाबालः अत्र जाबालस्य तत्र भवति आचार्यत्वम्। उपकोरिता उपकोसलः अविधानं तस्य। कोसलो ह वै उपकोसलः देशनिर्देशः, उपकोसलः देशनिर्देशः। तत्र देवदत्त नाम वनं, तत्र भवः दैवदत्तिः।
इस्कानगरी तत्र ऐं प्राजां देशे इति अस्य भाष्ये लिखितं। तो तद्वदिहा तद् उपकोसलः देशवास्तव्यः कश्चित् जी बटुः जी जी शांत उपकोसल वास्तव्यः कामलायनः कमलायनस्य पुत्रः कामलायनः सत्यकामी जाबाले सत्यकाम जाबालस्य जाबाले ब्रह्मचर्यम् उवास। तो तत्र 100 हवै वर्षाणि भगवान् प्रजापतौ ब्रह्मचर्यम् उवास इति अत्र इव ब्रह्मोपदेश लाभार्थ व्रतग्रहणपूर्वक गुरुकुलवास रूपः न तु वेदग्रहणार्थं प्रसिद्धोपकुर्वाण ब्रह्मचर्यवास रूपः। तत्र द्विविधा भवन्ति उपकुर्वाणः ब्रह्मचारिणः गुरोः सकाशात् अक्षरग्रहणं पदार्थग्रहणं तत्र साङ्गविद्या तं कृत्स्नं वेदम् अध्यापयीत कृत्स्नं साङ्गं वेदम् अध्यापयीत। तो तद्वद् उपकोसलः तत्र न उपसन्नः किन्तु ब्रह्मोपदेशार्थं तत्र उपसन्नः ब्रह्मोपदेशार्थम् उपसन्नाः भवन्ति नैष्ठिकाः। नैष्ठिकाः पुण्यलोकाः भवन्ति। उपकुर्वाणाः यतोहि येषाम् अक्षरग्रहणमात्रं भवति अत एव येषां बहु इतरादिवत् असौ इतर उपकुर्वाण पटुषु इव अस्य समावर्तनम् एतावता नाभूत्। तस्मात् ब्रह्मोपदेशार्थ गुरुकुलवास लिंगादेव अभयं भवभयविद्या ब्रह्म जिज्ञासु अवसीत्। गुरुकुलवास लिंगादेव तत्र गुरुवास लिंगः कथं प्राप्यते? बृहदारण्यकात्। गुरुकुले अत्यन्तम् अवसादयन् आत्मानं नैष्ठिकाः ये प्राचीनाः नैष्ठिकाः भवन्ति। इदानीं ये नैष्ठिकाः स्वरूपचैतन्य आनन्द इति एवे तु उक्त्वा सर्वत्र बहुबलिष्ठाः दृश्यन्ते। प्राञ्चाः गुरुकुले अत्यन्तम् अवसादयन् आत्मानं निवसन्ति ते भवन्ति स्म नैष्ठिकाः। तो नैष्ठिकः भूत्वा अत्यन्तम् आत्मानम् अवसादयन् तत्र यतोहि ये तत्र उपकोसलः तत्र स्थितः अत एव अस्य व्याधिभिः पीडितोऽस्मि अर्थात् तत्र गुरुशुश्रूषा अग्निपरिचर्यादिषु खेदखिन्नः ब्रह्मणः सर्वव्यापकत्वम् अनुसन्धातुं न शकितं मया अत एव अहं कीदृशोऽस्मि अत एव अहं खेदखिन्नोऽस्मि। अत्र व्याधिः नाम ये ज्वरकाशकामलादि व्याधीनाम् अत्र प्रसङ्गः नास्ति। व्याधिभिः परिपूर्णोऽस्मि नाशिष्यामीति। अत्र भङ्ग्या लोकसङ्ग्रहाय अपि एवं भवति। शक्नोति एव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः सुखी नरः। अस्य पूर्वं किं वर्तते? मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदा आगमापायन सोमृतत्वाय कल्पति अस्य पूर्वार्धं किम्? यं विहि न व्यथयन्ते ते पुरुषर्षभ पुरुषर्षभ समसुखदुःख समसुख दुखम धीर धीरं धीरः सोमृतत्वाय कल्पति। तो तद्वत् ये सुख दुःखादिभिः यतोहि अस्य असौ अस्य यथा न भवति यावत् असौ सुख दुःखादिभिः न व्यतीतः उपकोसलः तावत् तस्य ब्रह्मणि स्थितिः न सिद्ध्यति इत्यपि अस्य भीताय उपदेश्यत्वम्। यः भवभयं विप्यति भवं विप्यति भवे मरण जन्म भयं हृदय स्थं किं कस्य भद्रहरेः वर्तते उक्तिः वैराग्यशतके। भक्तिर्भवे मरण जन्म भयं हृदयस्थं यस्य जन्ममृत्युभीतिः नास्ति तस्य उपदेश्यत्वं नास्ति तस्य ब्रह्मविद्यायां तत्र अभयं वै जनक प्राप्नोति प्राप्तोसि यद्वा
ब्रह्मविदाप्नोति परम न विवेति कुतश्चन सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां सोऽश्नुते सर्वान् कामान् स ब्रह्मणा विपश्चिता न विभेति कुतश्चन आनन्दं ब्रह्मणो विद्वान् न विभेति कुतश्चन तत्र आनन्दं ब्रह्मणः विद्वान् न विभेति इति पूर्वमेव ये गुण्डसदृशाः ये निर्भीकाः भवन्ति तो तेषां भीतिरेव नास्ति जन्ममृत्युभयः नास्ति संसारभयः नास्ति तो ब्रह्मविद्यया किं कृतम् पूर्वं कं ब्रह्म इत्यादि छायापुरुष एव नोपद्यत इत्युक्तं तत्र यमाशः आशयः प्राणो ब्रह्म इत्येतद् जीवेऽपि प्राणसम्बन्धात् उत्पत्ति इदानीं भय इत्यादि यावद् भय इत्यादिकं भवति तावद् जीवत्वम् अपि भवति एव भवभय भीताय उपदेश्यत्वं जीवस्य नोपपद्यत इत्यर्थः पूर्वं कं ब्रह्म इत्यादि छायापुरुष एव नोपद्यत इति उक्तं तत्रयम् आशयः प्राणो ब्रह्म इत्येतत् जीवेऽपि प्राणसम्बन्धात् उपपद्यते प्राणो ब्रह्म कं ब्रह्म खं ब्रह्म क्वचित् प्राणो ब्रह्म इति पृथक् वर्तते कं ब्रह्म खं ब्रह्म इति पृथक् अंशः मन्यते क्वचित् प्राणो ब्रह्म खं ब्रह्म इति एकस्मिन्नेव वाक्ये समाविष्टम् अस्मदादीनां सांप्रदायिके ग्रन्थे एकस्मिन्नेव वाक्ये समाविष्टं वर्तते अत एव पूर्वसूत्रे च शब्द समुचित एव हेतुः अस्मिन् सूत्रे सर्वनाम्ना परामर्शनीयत्वेन व्याख्यातः शिवमणि भवतां नेट् सम्यक् चलति इदानीं पठितुं शक्यते जी स्वामीचरण भवभी भव भवभयभीतो भीतायोपदेश्यत्वं जीवस्य नोपपद्यत इत्यर्थः। पूर्वं कं ब्रह्म इत्यादि छायापुरुष एव न उपपद्यत इत्युक्तं तत्र अयमाशयः प्राणो ब्रह्म इति जीवेऽपि प्राणसम्बन्धात् उपपद्यते। कं ब्रह्म खं ब्रह्म इत्येतच्च यत्किञ्चित् धर्मावलम्बनभूताकाश साम्य साम्यवलौकिक सुख संबंधात् उपपद्यत इति अतएव पूर्वसूत्रे च शब्द समुचित एव हेतुः अस्मिन् सूत्रे सर्वनाम्ना परामर्शनीयत्वेन व्याख्यातः। इदानीम् अभ्युपगमवादं त्यक्त्वा वस्तुतः कं ब्रह्म इत्यादि जीवेपि न उपपद्यत इत्याह न जीव इति। ख शब्देन परमाकाशवाचिना भूताकाशवद् अनवच्छिन्नत्वलक्षकेण वा विशेषणात् सुखं निरतिशयमिति लभ्यते। अन्यथा लौकिक सुख साधारण्ये ख शब्दोपात्त विशेषण वैयर्थ्यापत्तेः तथा भूतं सुखं न जीवे संभवति इत्यर्थः। ननु ननु वस्तुकं वस्तु अवस्तु ननु अवस्तु कं ब्रह्म इत्यादौ निर्दिष्टं परं ब्रह्म तथापि वक्तृभेदाद् अग्निविद्या व्यवधानाच्च तत्प्रकरणान् अननुवृत्तेः अक्षिपुरुषो जीवः प्रतिबिम्बो वा स्यात् इत्याशंका निराकरणाय आह अत इति। अयमाशयः वक्तृभेदस्तावन् न प्रकरणविच्छेदकः आचार्यस्तु ते गतिं वक्ते इति वाक्येन आचार्यवचनजातं न स्वातन्त्र्येण किंचित् उपदेशार्थं प्रवृत्तं किन्तु अग्न्युपदिष्टावशेषित पूरणार्थमेव प्रवृत्तम् इत्यवगमात्। ननु अग्निभिः गतिमात्रस्य आचार्येण वक्तव्यतया अविशेषित्वात् प्रकृतस्य ब्रह्मणः स्थानस्य गुणजातस्य च वक्तव्यत्वेन अवशेषित्वात् अग्निपदिष्टायां ब्रह्मविद्यायां देवयान गतिमात्रस्य अन्वयो भवेत् न तु अक्षिवाक्यागमस्य। अक्षवाक्यर्थस्य जी तथापि सर्वनाम्नः प्रकृतपरामर्शित्वा स्वाभाव्याद् अक्षिपुरुषः प्रकृतं ब्रह्म भवेत् इति चेत् न तत्रैव गार्हपत्यादिविद्यासु य एष इति पदानां प्रकृतब्रह्मपरामर्शित्वा भावदर्शनात् यद्देशा सौम्येते अस्मद्विद्या चात्मविद्या च इति अग्निभिः स्वविद्यानाम् आत्मविद्यायाश्च भेदेन कीर्तितत्वात्
तत्र सर्वनाम्नः प्रकृतपरामर्शित्वं त्यक्तव्यं तर्हि अत्रापि गतिमात्रस्य अवशेषित्वात् अविद्याया निरपेक्षम् उपदिष्टत्वेन उपसंहृतत्वात् च तस्य प्रकृतपरत्वं त्यक्तव्यम् इति तुल्यम्। अर्चिविद्यायाः प्रकृतब्रह्मविद्यातः पात्नीवत् पशुयागात् तदनन्तर श्रुत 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 आज्ययागस्येव भिन्नत्वेपि अक्षिविद्याया गतिरेव प्रकृतब्रह्मविद्याया अपीत्यभिप्रायेण आचार्यतस्तु ते गतिं वक्तेति वचनोपपत्तिरिति चेत् उच्यते। उच्यते। तत्र अत्र पूर्वपक्षः अक्षविद्याया प्रकृतिब्रह्मविद्यातः पात्नीवत पशुयागात्, पात्नीवतम पशुयागः, ये अस्मिन् ज्योतिष्टो में बहूनि सवनानि भवन्ति। पात्नीवतस्य मे हारी योजनं किं भवति, पूतभृत्ताहवनीयं, तत्र एकैकं प्रतिदिनम् अथ श्वः पूते, तत्र एका पात्नीवत इति नाम यज्ञः भवति। पशुयागात् तदनन्तर श्रुतौ पशुयागः पात्नीवतानन्तरं पशुयागः भवति, एवं मीमांसायां लिखितम्। इति श्रुतौ इति श्रुत आज्ययागस्यैव पात्नीवतस्य मे आरी योजनस्य मे वर्तते रुद्री अस्मिन् कस्मिन् चमानुवाके पात्नीवत द्वितीयः पशुयागः, तृतीयः श्रुतयागः, तदनन्तरम् आज्ययागः। तो एवं येषां भिन्नत्वेति अक्षविद्यायाः गतिरेव प्रकृतिविद्यायाः अपि इति अभिप्रायेण आचार्यस्ते गतिं वक्ता इति वचनोपपत्तेः। ये आचार्यस्ते वक्ता यदि अग्निना यत् प्रोक्तम्, इतः अग्रे आचार्यस्ते वक्ता इति सूर्येण प्रोक्तम्। वृषभरूपः अग्नि कथयति मद्गुष्टे वक्ता, मद्गुरूपवायुः कथयति यत् हंसस्ते वक्ता, हंसरूपसूर्यः कथयति आचार्यस्ते वक्ता। तो आचार्यस्ते वक्ता इति तत्र पात्नीवतानन्तरं पशुयागानन्तरं श्रुत यागानन्तरं पशुयागानन्तरं श्रुत आज्ययागः। तो एवमेव आचार्यस्ते वक्ता आदौ मद्गुना उपदिष्टा, वृषेण उपदिष्टा, मद्गुना उपदिष्टा, हंसेन उपदिष्टा, तदनन्तरम् आचार्यस्तु वक्ता इति अभिप्रायेण आचार्यस्ते गतिं वक्ता इति वचनोपपत्तिः इति पूर्वपक्षः। अस्य मन्त्रस्य उपनिषद्वाक्यस्य अर्थः यदि एवम् ऊह्यते तर्हि तत्र ब्रह्म व्यतिरिक्तस्यापि अक्षपुरुषत्वं सिद्ध्यति इति चेत् उच्यते। पूर्वपक्षः सम्यक् अधिगतम् मुनिजी? जी स्वामिचरण। पूर्वपक्षस्य उदाहरणम् अपि ज्ञातम्। जी। इदानीम् इति चेत् उच्यते आचार्यस्तु ते गतिं वक्ता इत्यत्र गतिशब्दः अग्रे पठ्यताम्। करणव्युत्पत्त्या देवायानमार्गपरो न भवति, किन्तु कर्मव्युत्पत्त्या प्रकृतब्रह्मविद्या प्रथमं फल एव आकाङ्क्षोदयात् लोकान्तरभोग्यफलनिर्देशानन्तरमेव तत्प्राप्त्युपायमार्गाकाङ्क्षो काङ्क्षोदयौचित्यात् न च प्राग्ब्रह्मविद्यायाः फलं निर्दिष्टं तदङ्गभूतानाम् अग्निविद्यानामेव हि सरं लोकी भवति इत्यादिना फलम् अर्थवादेन वर्णितम्। अतएव आचार्यो लोकान् वाव किल सौम्यते अवोचन अहं तु ते तद्वक्ष्यामि इति अग्नयः स्वविद्याफलभूतान् अग्निलोकादीन एव अवोचन्, न तु ब्रह्मविद्याया महत्फलं तदहं वक्ष्यामि इति प्रतिजज्ञे। तस्मात् ततः प्रभृति यद्यावद् आचार्यवाक्यं मानवमावर्तं नावर्तन्त इत्येतत्पर्यन्तं तत्सर्वम् अग्न्यवशेषितफलरूपगत्यभिधानम् एव। तथा हि न तो किं वर्तते, न तो विद्यया देवलोक सूर्यना देवयानमार्गपरः इत्यत्र अधिकं योजनीयम्।
जी। पूर्वपक्षे देवयानमार्गपरः भवति इति पूर्वपक्षः आसीत्। तो अत्र एवम् अस्य योजना भविष्यति। स तु प्रकृतब्रह्म इति सर्वम् अग्न्यवशेषितफलरूपगत्यविधानमेव तथा हि न तु देवयानमार्गपरत्वम् अस्य अर्थः। गति इत्यस्य अर्थः। जी। एतावता अस्मिन् उपनिषद्वाक्ये गतिः गतिः इति यत् आचार्यस्तु ते गतिं वक्ता। तो गति इत्यनेन ये किं वर्तते शुक्लकृष्णगति ये ते जगतः शाश्वती मते एकया यात्यनावृत्तिं मन्यया अन्यया आवर्तते पुनः। जी। तो अस्य अस्मिन् गति यस्मिन् अर्थे प्रयुक्तं तस्य अत्र प्रसङ्गः इति पूर्वपक्षः। तब एतावता व्यावर्तितम्। जी। अग्रे अग्रे पठ्यते। तथा हि प्रथमं तावत् पुष्कर पलाशवाक्यं फलवर्णनात्मकम् इति निर्विवादम्। तद उपपादकः तदन्तरम् अक्षिस्थानोपदेशः। यद अक्षिस्थानोपदेशानन्तरम् अक्षिस्थानिनः महात्म्येनैव सर्पि सर्पि सर्पिरुदक सर्पिः उदकाद्यश्लेषं वर्णयति। तेन सकलपापश्लेषविदूरं स्वोचित अक्षस्थाने विद्यमानं ब्रह्मोपासनीयम् इति विधिः लभ्यमानस्तत् अ, तत् तत्क्रतुन्यायेन वर्णितफलोपपादको भवति। सलेपेऽपि अक्षिणीस्थानी माहात्म्यात् कोशे महा तत्तत् न्यायः अन्विष्यते। जी। ब्रह्मोपासनीयं तत्क्रतुः तत्क्रतुः तस्मात् क्रतुकुर्वीत यत् कुर्वीत क्रतुन्यायः ये पुरा पठितं तथा पठ्यत अन्विष्यताम्। स यत् क्रतुर्भवति संकल्पानुसारमेव फलं भवति इति एवमासीत् मम। क्रतुमयोऽयं पुरुषः स यत् क्रतुर्भवति तत् तत्क्रतुः भवति। अन्यश्लोके ये तत्क्रतुः अस्यैव तत्क्रतुः इति न्यायः। जी। तो तत्क्रतुन्यायेन वर्णितफलोपपादको भवति। सलेपेऽपि अक्षणे स्थानीयमाहात्म्याय यत् यत् सर्पिः आ आदि सर्पिः आदि किम् अस्ति तत्र स्पष्टं नास्ति संस्कृतः मम पाण्डुलिपि। को फलोपपादको भवति इत्यस्य अनन्तरं सलेपेऽपि अक्षिणी स्थानी महात्म्यायत् सर्पिरादि लेप लेपराहित्योक्तिः स्तुतिमात्रम् इति ततस्थानिनो निर्लेपत्वासिद्धेः न तस्य फलोपपादकत्वम् इति चेत् न सलेपेऽपि अक्षिणी सलेपा पुष्करपर्व इत्यादीनां अक्षिणी स्थानी महात्म्य आयत्त सर्पिरादि लेप राहित्योक्ति स्तुतिमात्रम् ततः स्थानिनो निर्लेपत्वासिद्धे अक्षिणीपुरुषः उपेति उदैति पाप्मना उदेति पापेभ्यः एवं कश्चित् ये वाक्यम् इदानीं न स्फुरति। तो तत्र निर्लेपत्वं स्थानिनः न सिद्ध्यसि इति अत्र सलेपे यदि लेपः अपि स्यात् तत्र स्थानिमहात्म्यात् सर्पिरादि लेपपरा लेपराहित्योक्तिः स्तुतिमात्रं तत्र स्थानिनः निर्लेपत्वम् अनेन न सिद्ध्यति न तस्य फलोपपादकत्वम् इत्येत न ये पूर्वपक्षः। स्थानिनः निर्लेपत्वं न सिद्ध्यति अनेन और सलेपेऽपि अक्षिणी
न किं वर्तते एका काटकश्रुतिः अपि वर्तते न लिप्यते लोकचक्षुषा अग्निर्यथैको भुवनं प्रविश्य सूर्यः यथैकः न लिप्यते दिनेश गर्ग जी बहिर्निर्गतः कश्चित् वैकल्यं स्यात् अच्छा अच्छा तो लोकचक्षुषा तत्र वैकल्ये वैकल्ये सति तत्र लेपः न भवति वैकल्ये लेपः न भवति सम्प्राप्तः वैकल्ये तत्र लेप निर्लेपत्वसिद्ध्यर्थम् और फलोपपादकत्वम् अनेन न सिद्ध्यति अनेन यः पुष्करपलाश पुष्करपर्ण इत्यादि श्रुतिभ्यः यत् प्रोक्तं न तस्य फलोपपादकत्वम् इति चेत् न तस्याः स्तुतित्वेपि एव स्तुतिपरत्वम् और तथा भूतस्तुतिद्वारा द्वारतया श्रुत्यन्तरेषु निर्लेपत्वे प्रसिद्धस्य परमात्मनः एव स्थानितया ग्रहणं प्राप्नोति तत्र स्थानी इत्यनेन कश्चित् अपरः न स्वीक्रियते किन्तु श्रुत्यन्तरेषु निर्लेपत्वं परमेश्वरस्य ब्रह्मणः एव परमात्मनः एव स्थानितया ग्रहणं भवति तथा यथा द्वयोः प्रणयन्ति तस्माद् द्वाभ्यामेति इत्यत्र प्रणयनवत् वत् द्वयोः परमणो महिम्ना चातुर्मास्याख्यो यज्ञ एव गच्छति इति हेतुमद्भाववर्णनम् द्वयोः प्रणयन्ति तस्मात् द्वाभ्यामेति इति यत्र प्रणयनवतः द्वयोः परमणो महिम्ना चातुर्मास्याख्यो यज्ञ एव गच्छति ये श्रुति वर्तते यथा ये उदाहरणं दीयते द्वयोः प्रणयन्ति तस्मात् द्वाभ्यामेति अत्र प्रणयनवत् द्वयोः प्रणयनवत् परमणोः महिम्ना चातुर्मास्याख्यो यज्ञ एव गच्छति हेतुमद्भाववर्णनस्य स्तुतित्वे तत्र प्रणयन्ति द्वयोः प्रणयनं भवति हेतुः और द्वाभ्याम् एति द्वाभ्यां प्राप्तिः भवति हेतुमद्भाववर्णनस्य स्तुतित्वेपि स्तुतिनिर्वाहकतया उरुवायितो यज्ञस्य यद्वरुणप्रघासाः साकमेधाश्चेति इति अर्थवादान्तरे पूर्वत्वेन संस्तुतयोः वर्णप्रघाससाकमेध परवणोरेव द्वयोरिति शब्दार्थतया ग्रहणम् द्वयोः प्रणयन्ति अस्मिन् द्वयोः इत्यस्य को अर्थः उरुवायितो यज्ञस्य अस्य यज्ञपुरुषस्य वरुणप्रघासाः साकमेधाः इति द्वौ अस्य यज्ञस्य उरु इति अर्थवादान्तरे ऊरुत्वेन संस्तुवयोः तत्र उरु नाम यत्र तत् शरीराभिधारणहेतुः उरुर्भवति उरुर्वर्यो वरुणस्ते गृणोतु एवं यज्ञस्य स्थित्यर्थं यज्ञस्य साफल्यार्थं प्रघासाः साकमेधाश्च वरुणप्रघासाः साकमेधाः यज्ञस्य उरु भवति इति स्तुतिः अत्र स्तुतिः वर्तते तद्वत् संस्तुतयोर्वरुणप्रघाससाकमेधपरवणोरेव द्वयोरिति शब्दार्थतया ग्रहणं द्वयोः प्रणयन्ति तस्मात् प्राप्यामेति एवमेव सर्वाणि एव एनं वामानि अभिसंश्रयन्ति य एवं वेद सर्वाणि वामनि नयन्ति य एवं वेद सर्वेषु लरिकेषु भाति च भाति य एवं वेद इत्यादि वाक्यान्यपि फलवर्णनात्मकानि अस्य अक्षुपुरुषस्य विद्यायाः फलवर्णनात्मकानि वाक्यानि सन्ति आद्येन वाक्येन हि सङ्कल्पमात्रसाध्य निखिलाभिः अभिमतवस्तुप्राप्तिमत्वं दहरविद्यायां ब्रह्मविद्याफलत्वेन प्रसिद्धं वर्ण्यते द्वितीयेन स्वभक्तेष्टवस्तुप्रापकं यं यं लोकं मनसा सव्यभाति यं यं लोकं मनसा सव्यभाति वृद्धसत्त्वः कामयते यञ्च कामम् तं लोकं प्राप्नुते
त्यक्तं च कामं तस्मादात्मज्ञं विहर्जयेत् भूति कामः। तो एवं ये श्रुतिः तत्फलत्वे प्रसिद्धं वर्ण्यन्ते। आत्मज्ञस्य य एवं वेद एवं वेत्तुः शुश्रूषा सेवा इत्यादीनां फलम् अस्मिन् वाक्ये रूपितम्। तृतीयवाक्येन च सस्वराट् भवति तेषां सर्वेषु लोकेषु कामचारो भवति इत्यादि श्रुतिप्रसिद्धं तत्फलं वर्ण्यते। श्रुत्यन्तरप्रसिद्धम् अस्य नाम भवति याचितमण्डनः न्यायेन। अन्यत्र श्रुतिः अस्मिन् प्रसङ्गे तत् साधयितुं पूर्वपक्षस्य वा व्यावर्तनाय या श्रुतयः मीमांसावाक्यानि वा या उदाहर्यन्ते तस्य नाम याचितमण्डनन्यायः। तत्फलोपपादकत्वेन च तत्तद्वाक्येभ्यः प्राक् ब्रह्मणः संज्ञतवामत्वभामनीत्वगुणा विधीयन्ते। वामनी च भामनी च ये अस्य एव उपनिषत्सु अस्मिन्नेव उपनिषदे विद्यते। अग्रे इमं मानवमावर्तं नावर्तन्त इति ब्रह्मप्राप्त्यनन्तरम् अनावृत्ति लक्षणं फलं वर्ण्यते। तच्च अमृतत्वाभयत्वविशिष्टतया। ఈ బ్రహ్మ ప్రాప్తి అనంతరం అనావృత్తి లక్షణ భయం భవతి తదనంతరం అమృతత్వ న తత్ర బ్రహ్మ ప్రాప్తి ప్రాప్తి అనంతరం అనావృత్తి లక్షణ ఫలం వర్ణ్యతే తచ్చ అమృతత్వ అభయత్వ విశిష్టతయా అథ మర్త్యో మర్తో భవతి అథ సో భయం గతో భవతి इति श्रुतिषु प्रसिद्धम् इति तदुपपादकत्वेन अमृतत्वाभयत्वगुणो विधीयेते। एवम् आचार्य सोपपादकं फलं वक्षति। फलोपपादकत्वेन ये मन्ये हंसः एवम् उपकौशलम् उपदिशति। फलोपपादकत्वेनैव स्थानगुणविधानम् अपि लप्स्यत इति कृष्णस्य अपि आचार्यवाक्यस्य सोपपादकफलप्रदर्शनत्वपरम् अभिप्रेत्य आचार्यस्ते गतिं वक्ता इति गतिमात्र अविधानपरिशेषः कृतः। यदि गतिमात्र परिधानशेषः कृतः अत्र ये तत्कृतन्यायेन लोकेतरगमनं देवयानप्रतिपत्तिः अत्र गतिपदेन न निर्दिश्यते। गतिशब्दो अच्छा अत्र गतिशब्दो देवयानमार्गपरः संगच्छत एव। अत्र गति अत्र ज्ञानीजीवः देवयानेन ब्रह्मलोकं न प्राप्नोति इति अत्र कश्चित् नियमः नास्ति। यदा अज्ञानीजीवः ब्रह्मनाड्या ब्रह्मलोकं प्राप्नोति एवम् अज्ञानीजीवः न प्राप्नोति इति नास्ति नियमः। अत एव गतिशब्दो देवयानमार्गपरः तदपि संगच्छत एव। तदा हि गतिशब्दो मार्गस्य उपदेश्यत्वाभिप्रायो न वर्णनीयः। गतिपदेन गतिशब्दस्य बहवः अर्थाः भवन्ति। अत्र मार्गस्य अनुपदेशेऽपि दहरवैश्वानरविद्यादिषु इव अनियमः सर्वेषाम् इत्यधिकरणे प्रदर्श्यमाग्रे वक्ष्यति। अनियमः सर्वेषां न्यायेन पञ्चाङ्गविद्योपदिष्टस्य एव तस्य प्राप्ति सम्भवा। अप्राप्य योग संसिद्धिं काम गतिं कृष्ण गच्छति। तत्र गतिशब्दं तत्र गमागम इति प्रसंगे नास्ति। किन्तु मार्गानुबन्धिनां विद्यान्तरसाधारण एतद्विद्यामात्रसाधारणरूपाणां केषाञ्चित् विशेषाणाम् उपदेश्यत्वाभिप्रायो वर्णनीयः। तत्र एतेन प्रतिपद्यमानाः इमं मानवम् आवर्तं नावर्तन्त इति विद्यान्तरसाधारणः पञ्चादिनिविद्याम् अनुपदिष्टो विशेषः। पञ्चादिनिविद्यायाम् एवं न उपदिष्टः। यद्यपि तत्र विद्यान्तरसाधारणः सर्वानां विद्यानाम् अपि तत्र तत्र मोक्ष एव फलम्। एकस्तु मोक्ष पाप्मना मोक्षः और मुक्तिरेव तावत् फलम्। यद्यपि पञ्चादिनिविद्यायाम् एवं नोक्तं तथापि अनुपदिष्टो विशेषः। तत्र यद्यपि तत्र किं भवति यत्र अनुपदिष्टः अनुक्तः भवति अनविहितान्वयः वाक्ये अनविहित अन्वयः अनविहितस्य यत् अन्वयः स्वयम् ऊह्यते तद्वदेव इहापि
ज्ञातव्यम्। अस्य हि अयम् अर्थः। अग्रे पठ्यते। अस्मिन् अक्षिपुरुषोपासके मृते पठ्यतां जी शिवम मणि जी। अस्मिन् अक्षुपासके मृते पुत्रादय शवकर्म पैत्रमैधिक संस्कारादिकं यदि कुर्वन्ति यदि वा न कुर्वन्ति उभयथापि तस्य अर्चिमार्गी गति प्राप्तिः अवश्यं भाविनी इति। अनेन विद्यांतरोपासकानां शवकर्म कर्माकरणेर्चिरादिगतौ गतिप्राप्तौ किञ्चित् कालं प्रतिबन्ध उन्नीयते इति अक्षिविद्यायां साधारण विशेषः। ये अक्षिविक्षा अक्षिणी पुरुष अक्षिपुरुषस्य उपासकः भवति तस्य ज्ञातिबान्धवाः यदि तस्य और्थदेहिकं नापि कुर्वन्ति तर्हि तस्य स तु तस्य मानव आवर्तं नावर्तते इति एव तस्य गतिर्भवति। यदि कुर्वन्ति तर्हि अपि भवति। यतोहि तस्य ये सपिण्ड शास्त्रे लिखितं स पिता सत्। पितुः अपि तस्य सपिण्डेषु तस्य केवलं सपिण्डेषु एव कस्यन्तरभावः न भवति किन्तु आसमन्तात् अव्यक्तात् परतरे नारायणे ततः ब्रह्मणि ब्रह्मणः यत्किमपि सृष्टं देवर्षि तिर्यक् मानुष्यादीनाम् अपि तस्य सर्वात्मभावं भवति। अतएव तस्य यदि कश्चित् औरदैहिकं नापि कुर्यात् तर्हि अपि तस्य किमपि न व्यति स तु अस्य विद्यायाः फलं प्रोक्तम्। अनेन विद्यान्तरोपासकानां किन्तु तत् अन्यत्र विद्यादिषु अन्यत्र विद्यानाम् उपासकानाम् एवं विधः फलं न प्रोक्तम्। अनेन विद्यान्तरोपासकानां शवकर्माकरणे अचिरादि गतिप्राप्तौ कञ्चित् कालं प्रतिबन्धं नीयते। यावत् तस्य सपण्डीकरणं मौरदैहिकं शाकादिकं न भवति तावत् ते मृते सति प्रेतसंज्ञा भवति, तदनन्तरं पितृसंज्ञा भवति, तदनन्तरम् अग्निश्वात्तादि पितृलोकान् प्राप्नोति। ततः विद्यायाः प्रभावेन स तु ब्रह्मलोकं प्राप्नोति। एवं सति अक्षिस्थानं संयतवामत्वादि गुणजातम् अपि तस्या असाधारणो विशेष इति तस्यापि देवयानमार्गप्राप्य फलोपपादकत्वेन तदनुबन्धित्वात् गतिशब्देन परिग्रहो अस्ति इति न काचित् असङ्गतिः। तो गतिशब्दस्य विसङ्गतिः स्यात् तत्र अस्माकं का हानि। किन्तु मुख्यतस्तु गतिः नाम आचार्यस्ते गतिं वक्ता अर्थात् स्वात्मा भेदेन अप्युपगम एव गति। अग्रे पठ्यताम्। एवमेव अक्षिस्थानं संयद्वामत्व यतो पठितं सर्वोऽपि अयमर्थः श्रुतोपनिषत्कगत्या विधानात् इति सूत्रेण विवक्षितः। उपनिषत्कगत्य विधानम् ये ग्रन्थः नास्ति किं शिवमुनि भवतां पुरतः? अस्मि समीचीनः। इतः सर्वोऽपि अयमर्थः एतावता गतिशब्दस्य ये केचन अर्थाः ऊहिताः ते सर्वे श्रुतोपनिषत्कगत्या विधानात् इति सूत्रेण विवक्षिताः। तत्र आद्यपरिहारे श्रुतोपनिषत्कस्य श्रुतमुखाकाश ये सुखाकाश मुखाकाश वा सुखाकाश एव। सुखाकाशरूप सुखाकाशः कं नाम सुखः अखम नाम आकाश। सुख सुखाकाश रूप ब्रह्मण उपकौशलस्य आचार्य वक्तव्यत्वेन अग्निभिः अवशेषितायाः फलरूपतायाः गतेः कृष्णेन अपि आचार्यवाक्येन अभिधानात्
द्वितीय परिहारे गतेः इत्यस्य मार्गरूपगत्यनुबन्धी विशेषणम् इत्यर्थ इति विशेषः। और तस्मात् वक्तृभेदेन तावत् न प्रकरणविच्छेद शङ्कावकाशः। अतएव न अग्निविद्याभिः भिः व्यवधानेनापि वक्तृभेद इति तद्वत् विद्यान्तरव्यवधानेन अपि आचार्यतस्तु त इति वाक्यापादितस्य एकवाक्यत्वस्य क्षत्यसम्भवात्। किंच अग्निविद्यानां विद्यांगत्वाद् अपि न व्यवधायकत्वं तदङ्गत्वं च तद उपक्रमगतोपसंहारम् अध्या तद उपक्रमगतोपसंहार मध्यपातित्वाद् अथ हैनम् इति पूर्वप्रकृतापेक्षावाचकेन अथ शब्देन अग्निविद्यानां ब्रह्मविद्यायाश्च सम्बन्धावगमाच्च सिद्ध्यति। न च अपहृते पापकृत्याम् इत्यादिना फलांतर प्रतिपादन अपहते हाँ अपहते पापकृत्याम् इत्यादिना फलांतर प्रतिपादनात् अंगत्वा संभवः। तेषां वाक्यानां ब्रह्मविद्यायाम् अग्निविद्यानाम् अंगतायां द्वार प्रदर्शनार्थतया तदंगानुगुणत्वात् तथा हि अपहते पापकृत्याम् इति वाक्येन तासां ब्रह्मोपासनानुवृत्ति प्रतिबंधक दुरित निवृत्तिकत्वम् उच्येत। लोकी भवति इति वाक्येन स एव एनं देवयानं पन्थानम् आसाद्य अग्निलोकम् आगच्छति इति इत्यादि श्रुतिषु अर्चिरादिमार्गे प्रथम पर्वत्वेन श्रुत अग्निलोक प्रापकत्वम् उच्यते। अग्निपासनानाम् अग्निलोक प्राप्ति फलकत्वमुच्यत्यात्। यद्यपि ब्रह्मोपासन एव अर्चिरादि पर्व प्राप्ति लभ्यत इति तदर्थं न उपासनान्तरम् अपेक्षते। तथापि विदुषो देहपातान्तरम् एव अर्चिरादिगति प्राप्तौ प्रतिबंधक सद्भावेपि तत् तिरस्कृत्य तदानीमेव तत्प्रापकत्वम् अनेन उच्यते। अन्यत्रापि तन्त्रागमेष्वपि लिखितम् एवं वेद ये अस्य विद्याया उपासकाः तत्र लिखति माहेश्वराभिनवगुप्तः तैललिप्ताङ्गः तत्र श्रीविद्योपासके अत्र अस्मिन् वर्तते रामसभाई महाभाव चाण्डालगृहे स्वपजगृहे काश्यां मरणयोः अन्तरं अस्याः विद्यायाः उपासकः काश्यां वा म्रियेत चाण्डालगृहे वा म्रियेत चाण्डालगृहे तैललिप्ताङ्गः अशुचिभूमौ स्थित्वा कृष्णपक्षे रात्रौ अपि यदि म्रियेत तर्हि अपि स तु सूर्य तत्र सुषुम्नानाड्या सूर्यलोकं वित्वा स कैवली भवति। सत्यः मुक्तिपक्षे तत्प्रापकत्वं तदानीमेव तत्प्रापकत्वम् अनेन उच्यते। ततः च अग्निविद्यारूपाङ्गविशेषानुग्रह प्रयुक्त एव अग्निविद्यारूप अंगविशेष अनुग्रह तत्र विशेषानुग्रहाश्च इत्यस्य व्याख्यानावसरे अत्र अग्निरूपाङ्गविशेषानुग्रह अत्र प्रोक्तं कि अन्य विद्या विषय फलत्वम् अपि भङ्ग्या अत्रैव सूच्यते। यतोहि तत्र फलत्वं सर्वासु विद्यासु षड्जधिका विद्याः छान्दोग्ये 32 विद्याः सन्ति। तासां फलं प्रायशः एकसदृशम् एव भाति च तपति च कीर्त्या यशसा और किं वर्तते भाति च तपति च यशसा कीर्त्या एवं अस्य अवान्तरफलं मुख्यं तु मानव आवर्तं नावर्तते मोक्ष एव अस्य फलं। तत् मोक्षफलम् अग्निविद्यारूपाङ्गविशेषानुग्रह प्रयुक्त एव अर्धो अथ यदु च एवस्मिन् इत्यादिना प्रदर्श्यत
इति तदपि वाक्यम् उपपन्नतरं भवति। सर्वमायुरेति जोग जीवति भाति च तपति च यशसा ब्रह्मवर्चसेन इत्यादि वाक्येन ब्रह्मोपासनायाः साक्षात्कारपर्यन्तत्वसिद्धये यावदायुरपेक्षितं तस्य सर्वस्य प्राप्तिः उच्यते। जोग जीवति वाक्येन आप्रायणं महरहर अनुवर्तनीयायाम् उपासनायां प्रत्यहं प्रवृत्तौ प्रतिबंधकानाम् अर्धप्राप्तिरोगनिवृत्त्यादि उपाय चिंताक्लेशानाम् अप्रसंगाय जोग उज्ज्वलं धनधान्यादि संवृत्तं रोगानभिभूतं च जीवनम् उच्यते। तो आप्रायणम् अहरहर मर्तनीया अस्यापि आप्रायणात् उपासना इति वाक्यस्य मीमांसा भविष्यति अग्रे। आप्रायणात् उपासना एक उपासनायाः अवधिः भवति यावदायुः। तो प्रत्यहम् अस्यावर्तनं क्रियते। तेन किं भवति अस्माकं पक्षे तु ब्रह्मविद्या यदि जीवन्मुक्ति सुखाय यदि कश्चित् तत्र उपजीव्यादि वैकल्येन जीवन्मुक्ति सुखे बाधा आयाति तो तर्हि कृतोपास्ति वेदान्तीनां कृते ब्रह्मविद्या सामर्थ्येन ब्रह्मविद्यायाः पुण्येन तत्सर्वम् उपतिष्ठति। अन्येषां तु तत्तत् प्रज्ञामान्द्य और अर्धप्राप्ति रोगनिवृत्त्यादि यत्किमपि ब्रह्मावगतौ ब्रह्मविद्यायां प्राप्तेः अनन्तरं जीवनमुक्तिसुखे यत्किमपि बाधकजातं तन्निराकरणाय तत्सम्पादनाय वा विद्योपासना विधीयते इति अस्माकं पक्षः। वस्य ततश्च अग्निविद्यारूप अंगविशेषानुग्रहप्रयुक्त एव अर्थो अथ यदुच्येव यदुच एव अस्मिन् इत्यादिना प्रदर्श्यत इति अस्मात् अग्रे श्वः विचारयिष्यामः। हाँ जी, बॉबी भट्ट जी। प्रणाम मिलते स्वामी जी में। जी साहब। और चिदाकाश एक ये ऋचोक्षरे परमे व्योमन ये मंत्रम कंठस्थं क्रियताम् अस्य हेनं वा कंठस्थं क्रियताम्। तांत्रिक पक्षे अस्यापि फलं तु समानम् एव भवति। और यदि ब्रह्म विद्या पक्षे भवति अक्षरेम परमे व्यतिरिचो यत्र यत्र सकला च देवता अस्य सौन्दर्यलहर्याम् अविवर्तते। गिरामाहुर्देवीं द्रुहिणगृहिणीम् आगमविदो हरे पत्नीं पदमां हरसहचरीं मद्रितनयां तुरीया कापित्वं दुरधिगमनसीमो महिमा महामाया विश्वं भ्रमयसि परब्रह्ममहि। अस्य अनुष्ठानेन सम्पूर्णं वाङ्मयम् अञ्जसैव स्फुरति। वेदः वेदार्थश्च विनैव किञ्चित् स्वल्पायासेनैव सर्वं ज्ञायते। इदानीं चिदाकाशनिवासिनीं मातृकाशक्तिमुपास्य प्राप्ताधिकारमाहात्म्यान् नक्षत्रेशादीन् वर्णयति। मातृका यदि तत्र ऋचोक्षरे परमे व्योमनि यतधिष्ठितं परमव्योमनि मातृका प्रत्यमर्श विमर्शरश्मिरूपेण प्रकाशरूपेण वा यत्किमपि सृष्टौ ब्रह्माण्डे यत्किमपि दृश्यते तत्सर्वम् अस्मिन्नेव लिखितम्। अस्मिन्नेव तस्य स्वस्मिन्नेव तत् तदंबरगतैः भूयते। सारवाः तैः तदंबरगते चिदंबरगते। पूर्वं प्राक्तने तृतीये तृतीये श्लोके यः चिदंबरः मीमांसितः ऋचोक्षरे परमे व्योमः तस्मिन् अन्यत् किं किं भवति इति अस्मिन् श्लोके निरूप्यते। वह्निभानुशशिविद्युतातपम् वह्निभानुशशिविद्युतातपम् ज्योतिरिङ्गणनभः शरादयः
ज्योतिरिङ्गणनभश्चरादयः याः स्फुरन्ति हृदयेऽपि सारवाः याः स्फुरन्ति हृदयेऽपि सारवाः तैः तदम्बरगतैर्भूयसे तैः तदम्बरगतैः भूयते। अग्निः सूर्यः चन्द्रमा विद्युत् आतपं प्रकाशः तेषां ज्योतिः रिङ्गण ये ज्योतिः ज्योतिर्गणानां भगणानां भगणाः ग्रहाणां पर्याय भगणयो नक्षत्राणि वाव भगणः नक्षत्रपर्यायः ग्रहपर्यायः वा राशिपर्यायः स्वामी। भगणः तो भगणादयः नक्षत्राणि अपि सन्ति। नक्षत्र भगणः भासमानाः इङ्गण रिङ्गण नभश्चरादयः येषां रिङ्गणं किम् अच्छा ये पूर्वे यत् प्रोक्तं तथासीत् ऋजोक्षरे परमे गोमन् इति एकं सूक्तं वर्तते ऋग्वेदे तस्य नाम इदानीं न स्मृते अस्य वामसूत्रे द्वितीयं वर्तते आत्मसूक्ते अहं रुद्रेविरवशुविश्चरामि वर्तते अहमेव वात इव प्रवाम्यारभवाण भुवनानि विश्वा तस्य अत्र अहं रुद्रेविरवशुविश्चरामि अहम् आदित्येव विश्वदेवैः तत्सर्वं तैः तदम्बरगतैः भूयते तस्मिन् ये याः हृदयेऽपि सारवाः स्फुरन्ति चित्शक्तिः अन्तरपि वर्तते ये नारायणसूक्ते किं वर्तते तस्मिन् सर्वं प्रतिष्ठितं स ब्रह्मा स शविः स हरिः सेन्द्रः सोऽक्षरः परमस्वराट् तस्मिन् सन्निवारशूटवत् तन्वी पीता भास्वत्यरूपमा तस्याः शिखायां मध्ये परमात्मा व्यवस्थिता स ब्रह्मा स शिवः स हरिः सेन्द्रः सोऽक्षरः परमस्वराट् ऋतं तस्मिन् ज्योतिषि निवारशूकवत् तन्वी तस्य अणुत्व अणोरणीयान् महतो मह्य तस्मिन् सर्वं प्रतिष्ठितं बहिः यत्किमपि विद्यते सूर्यचन्द्रनक्षत्रादयः ताराः तारागणाः नक्षत्राणि यत्किमपि राशयः तानि सर्वाणि हृदयेऽपि सन्ति बहिरपि सन्ति तो येषां तर्हि प्रोक्तं प्राप्ताधिकारमाहात्म्यान् ये स्वशरीरे न्यासादिकं कुर्वन्ति गणेश ग्रह नक्षत्र योगिनी राशि एतेषां गणेश ग्रह नक्षत्र योगिनी राशि रूपिणी और मंत्र मातृका पीठ रूपिणी पीठन्यासम ये स्वशरीरे प्रत्यहं कुर्वन्ति तेषां कृते उक्तं तद्रागमेषु न तेषां पूज्यः लोकेषु मातृपितृमुखो नरः यह ब्रह्मांडे यत्किमपि जातं तत्सर्वं स्वशरीरे न्यस्य यः स्वात्मा भेदेन अभ्युपासीनः तस्य कृते लोके कश्चिदपि पूज्यः नास्ति मातृपितृमुखो नरः तस्य स वन्द्यः सर्वयोगिनां सर्वेऽपि योगिनः अत्र योगिनः नाम युयुक्षवः ये योगम् आरुरुक्षन्ति ते सर्वेऽपि तं नमस्कुर्वन्तु तेषां तेभ्यः येषां नमस्कारेण तेषां योगसिद्धिर्भविष्यति किन्तु येभ्यः यदि कश्चित् रम्यते तस्य अनिष्टं वा प्रत्युत स्यात् याः स्फुरन्ति हृदयेऽपि सारवा सारवा इत्यस्य सारः रश्मयः सारवाः सारं वान्ति इति रश्मि लहर्यः इति अस्य अर्थः शक्यते यत् अप्रसिद्धम् अत्र प्रसिद्धानि अपि बहूनि पदानि जीवान् वान्ति बलवतो जीवान् वान्ति प्रापणक्रमेण तत्तेषां तत्तत् कर्मानुसारेण गतिं प्रापयन्ति वा गति गन्धर्यो वाति अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा वर्ष्मणा उपस्पृशामि ये इदानीं तत्र सस्पन्दत्व अर्थात् सशिक्षोन्मेषवत्या स्पन्दात्मिकया मया सम्पूर्णं ब्रह्माण्डजातं स्वशरीरेण कलेवरेण स्पृष्टं सर्वम् अहं व्याप्नोति व्याप्य स्थिता अस्मि इति आत्मसूक्तस्य अर्थः सारांशः अपि अस्मिन् श्लोके गृहीतं वर्तते।
त्रिलोक्यां चतुर्दश भुवनेष्वपि वा निवसन् आब्रह्मस्तम्भपर्यन्तो जीवराशिः चिदाकाश ऐश्वर्याः क्रीडात् बहिर्नास्ति न वा भवितुं शक्यत एव। स्पन्दकारिकायां लिख्यते तस्मात् सर्वार्थचिन्तासु शब्दार्थचिन्तासु न सावस्था न या शिव। शब्दसु अर्थसु चिन्तासु कापि अवस्था यादृशी नास्ति या शिव बहिर्भूता स्यात्। एवमेव इहापि प्रोक्तं तत्सर्वं क्रोडात् मातुः क्रोडात् चिदाकाश ईश्वर्याः क्रोडात् बहिर्भवितुं न शक्नोति न वा भवितुं शक्यत एव तस्याः सर्वाधिष्ठानत्वात्। तदुक्तम् अजडप्रमात्रसिद्धौ उत्पलदेवेन यद्यप्यर्थसति प्राणपुर्यष्टकनियन्त्रिते जीवे निरुद्धा तत्रापि परमात्मनि सा स्थिता। प्राणपुर्यष्टक नियंत्रिते जीवे यद्यपि अर्थस्थितिः जीवे निरुद्धाः तत्रापि सा आपाततः परमात्मनि एव स्थिताः। कथमयथा भवन्ति भुवि दत्तपदानि नृणाम् इत्यादिवत् इहापि उह्यते। प्राणपुर्यष्टकं किं भवति? चितिश्चित्तं च चैतन्यं चेतनाद्वयमेव च कला प्राणशरीरं च पुर्यष्टकमुदाहृतम्। एवं विधम पुर्यष्टकम यद्यपि स्थित्यर्थम प्राणपुर्यष्टकेन नियंत्रितः जीवः वर्तते और सा स्थितिः निरुद्धाः तथापि तस्यामपि दशायां सा परमात्मनि एव आपाततः स्थिताः। तो सा एव परमात्मा सा एव स्पन्दशक्त्यात्मिका बलवती चित्तशक्तिः तस्याः सर्वाधारत्वात् तस्या बहिर्भूतं किमपि नास्ति। यत् धावन वा यत्पदं गच्छेत् तत्र स्पन्दः प्रतिष्ठितः। अतिक्रुद्धप्रहृष्टो वा किं करोमि इति वा मृशन् धावन वा यत्पदं गच्छेत् तत्र स्पन्दः प्रतिष्ठितः। तो स्पन्दस्य सर्वव्यापकत्वात् स्पन्दं उपनिषदापि एवं कथयन्ति। उपनिषत्सु अपि वर्तते किं पूर्वमर्षत् तद्धावतो अन्यान् अत्येति तिष्ठत् तस्मिन्नपो मातरिश्वा दधाति। तथा धावतान् धावन् यत्र गच्छति स तत्र पूर्वमेव अत्येति तिष्ठन्नेव धावमानान् मनेन्द्रियादीन् यत्र क्वापि येषां गतिर्भवति स एकस्मिन्नेव स्थाने स्थितः सन्नपि तत्र पूर्वमेव वर्तमानः व्यापकत्वात्। एवं भगवती चित्शक्त्यात्मिका भगवती अपि एवं सर्वेषाम् आधारभूता तत्र अंतः बहिरपि च जगत् अंतः हृदयाकाशेपि और बाह्याकाशेपि परमाकाशे तु बाह्याभ्यन्तर भेदः एव विगलितः तत्र विगलितं तत्र तादृशः भेदः नास्ति। अत एव प्राणबुद्धि देहेन्द्रिय यन्त्रिते जीवार्थक्रियाकारित्वं यद्यपि तथापि युगपदेव परमात्मन्यपि तदस्ति। परमात्मा शिव एव स्वेच्छानुगुणं जीवत्वं गृहीतवान्। परमात्मा स्वभाव प्रच्छादन पटुः। यथा ये प्राचीन काले राजानः स्वराजवेशं परित्यज्य साधारण लौकिक नागरिकवत् वासांसि धृत्वा राजभटा साधारण राजभटवत् व्यवहरन्ति स्म रात्रिचर्यायां निशाटने। यतो हि स्वस्व साम्राज्यं स्वसम्राट भावम् आच्छाद्य स्वभावम् आच्छाद्य साधारणतया यथा प्रजासु विहरन्ति स्म एवमेव परमशिवः कञ्चुकित इव परप्रमात्र भावम् इव गतः तत्र संकुचित इव अपरप्रमात्र भावं प्राप्तः सन्नपि तथापि तद्वद पञ्चकृत्यानि करोति। तर्हि संवेग अनुवृत्तिवशात् स यथा तस्य पञ्चकृत्यकारित्वं तथैव जीवभावमापन्नस्य पशुभावमापन्नस्य अभिपरमेश्वरस्य पञ्चकृत्यकारित्वं यथावत् भवति। तो एतावता ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पञ्चकृत्य विधायिने चिदानन्दघनस्वात्मा परमार्थावभासिने प्रणम्य